नितं कपालं डमरुस्नैव वरदाभयमूलकं टङ्कञ्च दशतीं देवीं धनभरणभूषितं ॐ हुं महेशज्यै नमो नमः तत्पद्मकं महेशज्यै नमः ईशगन्धं महेशज्यै नमः ईशधूपदीप स्वचन्दनगन्धपुष्पं महेशज्यै नमः ॐ महेश्वरी मातु खमस्य ॐ चामुण्डं अट्टहासं पुकटितदशनं भीमभक्तं त्रिनेत्रं नीलाम्भोज प्रभावं प्रमोदितपुषां नरमुण्डलिमालं खड्गं शूलं कपालं नरशिरघोटिकं केटकं धारयन्तीं पितारुरं प्रमत्तं मधुमत्मुदितं भवेच्चण्डरूपं ॐ ह्रीं चामुण्डायै नमः तत्पादकं ह्रीं चामुण्डायै नमः धूपदीपगन्धपुष्पं ॐ ह्रीं चामुण्डायै नमः ॐ नमो चामुण्डमातु खमस्य ॐ कौमारीं कुङ्कुमभासं त्रिनेत्रं शिखिसंस्थितं चतुर्भुजं शक्तिपशङ्कुशाभयधारिणं अलङ्कारो संयुक्तं प्रमत्तं परिचिन्तयेत् ॐ ह्रीं कौमार्यै नमः तत्पादकं ह्रीं कौमार्यै नमः धूपदीप सचन्दनगन्धपुष्पं ह्रीं कौमार्यै नमः ॐ कौमारी मातौ खमस्य